नमस्तु महाविद्विषावहे ओम शांति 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 ओम अथ पुरुषो हवै नारायणो अकामयत प्रजा श्रीये एते नारायण प्राणो जायते मनः सर्वेन्द्रियाणि च खं ज्योतिर्वायुरापः पृथ्वी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापत प्रजायन्ते नारायणात् द्वादशादित्यारुद्रा वसवः सर्वाणि छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद् ऋग्वेद शिरोधिते अथ नित्यो नारायणः ब्रह्मा नारायणः शिवस्य नारायणः शक्रस्य नारायणः कालस्य नारायणः दिशस्य नारायणः विदिशस्य नारायणः ऊर्ध्वं च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदं सर्वं यद्भूतं यच्च भव्यं निष्कलंको निरंजनो निर्विकल्पो निराख्याता शुद्धो देवो एको नारायणः न द्वितीयस्ति कश्चित् एवं वेद स विष्णुरेवति स विष्णुरेवति स विष्णुरेवति एतद् यजुर्वेद शिरोधिते ओम इत्याग्रे व्याहरे तमिति पश्चात् नारायण इत्वरिष्ठात् ओम इत्येकाक्षरमिति द्व्यक्षरे नारायण इति पञ्चाक्षराणि एतद्वै नारायण साष्टाक्षरं पदं यो वै नारायण साष्टाक्षरं पदं बध्येति अनुपब्रुवः सर्वमायुरेति विन्दति प्राजापत्यं राजस्पोकं गौपत्यं ततो अमृतत्वम् अश्नुते ततो अमृतत्वम् अश्नुते ततो अमृतम् अश्नुतः एतत् छाम्बेद शिरोदिते ओं प्रतिगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति ताने कदा समुत्पदे तद् ओमिति मुक्तामुच्यते योगी जन्मसंसारवन्दनं ओं नमो नारायण इति मन्त्रोपासकः वैकुण्ठं भुवनं गमिष्यति तडिदं पुण्डरीकं विज्ञानगणं तस्मात् मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो देवमधुसूदन ब्रह्मण्य पुनरीकाक्ष ब्रह्मण्यो विश्वरचित इति सर्वतस्तमेकं वै नारायणं कालप्रसम कालं परं ब्रह्मोम एतत् अथर्वशीद अथर्वशीर्वाधिते ओं प्रातर्दियानो रात्रकृतं पापं नाशे।